श्रीमद् वाल्मीकि रामायणं सुंदरकांडं तृतीयः सर्गः निशिलंकां प्रविशन्तं हनुमन्तं लंकाभिमानिनी महाराक्षसी प्रत्यक्षीभूय पाणितलेनाभिहत्य प्रत्यषेधत्। अतो हनुमता नारीति वाममुष्टिना मंदं ताडितापि विह्वला कपिना त्वयि पराजितायां लंका विनाश समयः संप्राप्तः इति विद्धीति ब्रह्मणो वचो निवेदयन्ति पुरः प्रवेशम् अन्वजानात्। स लम्बशिखरे लम्बे लम्बतोय लम्बतोय तसन्निभे सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः निशिलङ्कां महासत्त्वो विविशे कपिकुञ्जरः रम्यकाननतोयाढ्यां पुरीं रावणपालिताम् शारदाम्बुद शारदाम्बुदरं बुदरप्रख्यैर्भवनैरुपशोभितां सागरोपमणि मणिघोषां सागरनील नीलसेवितां सागरानीलसेवितां सुपृष्टबलसम्प्रोष्टां तद्यथैव विटपावतीम् चारुतोरण निर्यूहां पांडुरद्वार तोरणां भुजगाचरितां गुप्तां शुभां भोगवती मम तां सविद्युद्धनाकीर्णां ज्योतिर्गण निषेवितां चंडमारुत निर्हातां यथा चाप्यमरावतीं शातकंपेन महता प्राकारे ृताम किंकिनी जालघोषाभिः पताकाभिरलंकृताम् आसाद्य सहसा हृष्टः प्राकारगपि पेदिवान् विस्मयाविष्ट हृदयः पुरीमालोक्य सर्वतः जाम्बूनदनमयि मयैर्द्वारैर् वैद्वूर्य कृतवेदिकैः मणिस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैः राजतामलपाण्डुरैः वैदूर्य कृतसोपानैः स्फटिकान्तरपांसुभिः चारुसञ्जननोपेतैः स्वमीपोत्पतितैः शुभैः क्रौञ्जबर्हिणसङ्गुष्टैः राजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः परिनादितां वस्वोकसार प्रतिमां समीक्ष्य नगरीं ततः स्वमिवोत्पतितां लंकां जहर्ष हनुमान् कपिः तां समीक्ष्य पुरीं लंकां राक्षसाधिपते शुभां अनुत्तमां ऋद्धिमतीं चिन्तयामास वीर्यवान् नेयमन्येन नगरी शक्या दर्शयितुं बलात् रक्षिता रावण बलै उद्यतायुध पाणिभिः कुमुदाङ्गद योर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद् भूमिर् विविधयोरपि विवस्वतस्तनूजस्य हरेश कुशपर्वणः वृक्षश्च कपि मुख्यस्य मम चैव गतिर्भवेत् समीक्ष्य च महाबाहो राघवस्य पराक्रमं लक्ष्मणस्य च विक्रान्तम् अभवत् प्रीतिमान् कपिः ताम् तत्त्वनसनोपेतां गोष्ठागारवता वतं सिकां यन्त्रागारस्तनिमृद्धां प्रमदामिव भूषितां तां नष्टतिमिरां दीपैर्बास्वरैश्च महाग्रहैः नगरीं राक्षसेन्द्रस्य सददर्श महाकपिः
अत सा हरिशार्दूलं प्रविशन्त्रं महाकपिं नगरी स्वेन रूपेण ददर्श पवनात्मजं सा तं हरिवरं दृष्ट्वा लंका रावण पालिता स्वयमेवोत्थिता तत्र विकृतानन दर्शना पुरस्तात्तस्य वीरस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादम् अब्रवीत् पवनात्मजं कस्त्वं केन च कार्येण इह प्राप्तो वनालय कथय स्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते न शक्यं कल्वियं लंका प्रवेष्टुं वानरत्वया रक्षिता रावण बलै अभिगुप्ता समन्ततः अतत्तामब्रवीद्वीरो हनुमानग्रतस्थितां कथयिष्यामि तत्त्वं यं यां त्वं परिपृच्छसे का त्वं विरूपनयना पुरद्वारेव तिष्ठसे किमर्थं चापि मां क्रोधान् निर्भत्सयसि दारुणे हनुमद्वचनं श्रुत्वा लंका सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतिज्ञा प्रतीक्षा दुर्दर्शा रक्षामि नगरीमिमां नव शक्यं मामवज्ञाय प्रवेष्टुं नगरीमिमाम् अद्य प्राणैः परित्यक्तः स्वप्यसे निहतो मया अहं हि नगरी लंका स्वयमेव प्लवङ्गम सर्वतः परिरक्षामि अतस्ते कथितं मया लंकाया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठ स्थितशैल इवापरः सतां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः अब्रभाषेत मेधावी सत्त्ववान् प्लवगर्यभः द्रक्ष्यामि नगरीं लंकां साटप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरं मामनिर्जित्य दुर्बुद्धे राक्षसेश्वर पालितां न शक्यं ह्यद्यत्ते द्रष्टुं पुरीयं वानराधम ततस्स हरिशार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतं ततः कृत्वा महानादं सा वैलंका भयंकरम् तलेन वानरश्रेष्ठं ताडयामास वेगिता ततस्स हरिशार्दूलो लंकया ताडितो भृशं ननादं सुमहानादं वीर्यवान् मारुतात्मजः ततस्स संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिना बीजगानैनां हनुमान् क्रोधमूर्छितः स्त्री चेति मन्यमानेन नातिक्रोध स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृतानन दर्शनां ततस्तु हनुमान् वीरस् तां दृष्ट्वा विनिपातितां कृपां चकार तेजस्वी मन्यमानस्त्रियं च ताम् ततौ वै वृषमुष्टिना मुद्विग्ना लंका सा गद्गदाक्षरम् उवाच गर्वितं वाक्यं हनुमन्तं प्लवङ्गमं प्रसीद सुमहाबाहो
पुत्राय स्वहरि सत्तम समये सौम्य तिष्ठन्ति सत्ववन्तो महाबलाः अहं तु नगरी लंका स्वयमेव प्लवंगम निर्जिताहं त्वया वीर विक्रमेण महाबल इदं च सत्यं शृणु मे ब्रुवन्त्या वै हरीश्वर स्वयं स्वयं भुवा दत्तं वरदानं यथा मम यदा त्वां वानरः कश्चिद् विक्रमाद् वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतं सहि मे समयः सौम्य प्राप्तोऽद्य स तव दर्शनात् स्वयंभूविहितः सत्यो न तस्यास्ति व्यतिक्रमः सीता निमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालितां विदस्त्व ख सर्वकार्याणि यानि यानि ह वाञ्छसि प्रविश्य शापोपहतां हरीश्वरः पुरीं शुभां राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः।